Chintasmiti Purananam Alayam Karunalayam Namami Bhagavat Pada Shankaram Loka Shankaram Apara Karuna Sindhum Jnanadam Shanta Rupinam Shri Chandrasekhar Gurum Pranamami Mudan Maham विश्वकर्मा विमाना आद्याय धाता विधाता परमोद संद्रक तेषामिष्टानि समिषा मादन्ति यत्र सप्तऋषीन् पर एकामाहुः यो नः पिता जनिता यो विधाता धामा निवेद भुवनानि विश्वा यो देवानान्नामधा तज्ञासम् प्रश्नम् भुवानायन्त्यन्या तकायान्तद्रवीणग्रासमस्मार्षाय पूर्वे जरितारो न भूना असूर्ते सूर्ते रजासि निषत्ये ये भूतानि समकृण्वन्निमानि परो दिवा पर येना पृथिव्या परो देवेभिरसूरैर्यदस्ति कग्रस्विद्गर्भम् प्रथमम् दध्रापो यत्र देवाः समपश्यन्त पूर्वे तमिद्गर्भम् प्रथमम् दध्रापो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पितम् यस्मिन् विश्वानि भुवनानि तस्थुः नतम् वेदाथय इमा गजानान्यद्विष्माकमन्तारम् बभूव निहारेण प्रावृता जल्प्या च सुसृपा उक्थशासश्चरन्ति विश्वकर्माह्यज निष्टदेव आविद्गम् धर्वो अभवद्वितीयाः तृतीयः पिता जालितौषाधीनामपाङ्गर्भम् व्यर्थात् पुरुत्रा आशुशिषा नो वृषभो न भीमो घानाघनः शोभानश्चर्षणीनाम् सङ्क्रन्दा नो निमिष एकवीरशतज्ञसेना अडयत्साकमिन्द्राः सङ्क्रन्दानेना निमिषेण जिष्णुना युत्कारेण दुश्च्यवनेन धृष्णुना तदिन्द्रेण जय ददत्साहध्वंयुधो नर इषो हस्तेन वृष्णा शैषो हस्तैस्तने शङ्गभिर वशी सग्स्रष्टा स युधीन्द्रो गणेन सग्गासृष्टजित्सोमपाबाहुषद्युग्रधन् वा प्रदेहिताभिरस्ता प्रहस्पते परीदीयारथेन रक्षोहा मित्रा अपवाधमानः प्रभञ्जन् सेनाः प्रमृणो युधाडयन् अस्माकामेऽध्य वितारथानाम् बलविज्ञायस्थ वीरः प्रवीरः सहस्वान् बाजी सहमान उग्रः अभिवीरो अभिसत्पासहो जागैत्रामिन्द्ररथमादिष्ट गोविद गोत्रभिदम् गोविदम् वज्राबाहुञ्जयन्तमज्म प्रमृणन्तमोजासा इमग्गास जाता अनो वीरयध्वमिन्द्रज्ञासखायो अनुसग्गाराभध्वम् अभिगोत्राणि सहसा गाः मानोदयो वीरशतमम् निरिन्द्राः दुश्च्यवनः प्रोतनाशाळ युद्ध्योऽस्माकग्गासेना अवतु प्रयुत्सु
इन्द्र आसान नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमाः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानाम् मरुताग्नाशर्धा उग्रम् महामानसाम् भुवनस्यवानाम् घोषो देवानाम् जयतामुदस्तात् ओ